ॐ श्री परमात्मने नमः। सूर्यस्पर्धिकिरीटमूर्ध्वतिलकप्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमार्द्रहसितोल्लासं सुनासापुटं गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यहारपटलश्रीवत्सदीप्रं भजे। केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कितः श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारिपङ्केरुहां काञ्चित् काञ्चन काञ्चिलाञ्छितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदं यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो। तत्तादृङ्मधुरात्मकं तव वपुस्सम्प्राप्य सम्पन्मयी सा देवी परमौत्सुका चिरतरं नास्तेष्वभक्तेष्वपि तेनास्या बत कष्टमच्युत विभो। त्वद्रूपमानुज्ञकप्रेमस्थैर्यमयादचापलबलाच् चापल्यवार्तोदभूत् लक्ष्मीस्तावकरामनीयकहृतै वेयं परेष्वस्थिरेति अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। ये त्वद्ध्यानगुणानुकीर्तनरसा सक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितः प्रस्तावदत्तादरा। एवं भूतमनोज्ञतानवसुधा निष्यन्दसन्दोहनं त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वतां सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकं व्याहिञ्चत्यपि शीतबाष्पविशरैरानन्दमूर्च्छोद्भवैः। एवं भूततया हि भक्त्यभिहितो योगस्य योगद्वयात् कर्मज्ञानमयाद्वृषोत्तरमतरो योगीश्वरैर्गीयते। सौन्दर्यैकरसात्मके त्वयि खलु प्रेमप्रकर्षात्मिका भक्तिर्निःश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभा। निष्कामन्नियतस्वधर्मचरणं यत्कर्मयोगाभिधं त्वद्दूरेत्यफलं यदोपनिषदज्ञानोपलभ्यं पुनः तत्तौ व्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो। त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयशिश्रेयसी अत्यायासकराणि कर्मपटला नाचर्यनिर्यन्मला बोधे भक्तिपदे तवाप्युचितताम् आयान्ति किं तावतां क्लिष्ट्वा तर्कपदे परं तव वपुर्ब्रह्माख्यमन्ये पुनः चित्ताद्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः। त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पदप्रेम प्रौढिरसाद्रता द्रुततरं वातालयाधीश्वरा। श्रीहरये नमः।